प्राणानामालयं करुणालयं नमः कपिवत्पादशङ्करं लोकशङ्करम् आपदापहरकारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् मनोजवं मार्गतुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूरमुख्यं श्रीरामदूतं सरसा नमामि श्रीराघवं दत्तदात्मजमप्रमेयं श्रीरामपदें रघुकुलामये रत्नदीपम् रामाय रामभद्राय रामचन्द्राय वेदवे रघुनाथाय नाथाय श्रीराय प्रजये नमः श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनामवरानने प्रजानात्मजगात्राय कामिदात्मप्रदाय किंसै प्रद्वेक्षणनाथाय श्रीनिवासाय मङ्गलम् वन्दे शम्भोमापदें प्रवरं वन्दे जगत्कारणं वन्दे प्रणयभूषणप्रदरं वन्दे पशूनां पदें वन्दे सूर्यशताङ्गवर्णनयनं वन्दे मुकुन्दप्रियं वन्दे भक्तजनात्रयं सुगुणदं वन्दे शुभं शङ्करं नारायणसमारम्भं शङ्कराचार्यमध्यमम् आत्माचार्यपर्यन्तं वन्दे गुरुपरम्परं श्रीगुरुभ्यो नमः श्रीमहागणाधिपतये नमः श्रीमहागणाधिपतिदेवताभ्यो नमः प्रातःकाले यथाशक्ति सुप्रैलोकसंप्रदाहं गौरवनामं विष्णुर्वै सकलाय भवाम केशवाय स्वाहा नारायणाय स्वाहा माधवाय स्वाहा गोविंदाय नमः विष्णवे नमः मधुसूदनाय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः अमोघाय नमः संकर्षणाय नमः वासुदेवाय नमः प्रसन्नाय नमः अदत्ताय नमः पुरुषोत्तमाय नमः अदोक्षदाय नमः नारसिंहाय नमः अच्युताय नमः जनार्दनाय नमः उपेन्द्राय नमः हरे नमः श्रीकृष्णाय नमः श्रीकृष्णपरब्रह्मदेवताभ्यो नमः ओम् प्रणमसप्रब्रह्मर्षिः उत्तिष्ठन्तभूतविचाराः एतेषां भूमिधारकाः एतेषामपि रोदने ब्रह्मकर्मसमारभे ब्रह्मसंहसमारभे श्रीमहाकाशीविश्वनाथस्वामिदेवताभ्यो नमः सुप्रैतो सुप्रसन्नवरदा बन्धोरभवन्तरः केशवदेवता सुप्रैतो सुप्रसन्नवरदा बन्धोरभवन्तरः ओम् सुभाभ्यां शुभे शोभने मुहूर्ते आच्छब्रह्मणः द्वितीयप्रहरार्थे श्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बोद्वीपे भक्तवर्षे वर्धखण्डे अस्मिन् वर्तमानेन व्यवहारिकचान्दमानेन गर्भवादीं षष्ठिसंवत्सराणां मध्ये श्रीमतो क्रोधिनाम संवत्सरे मध्ये श्रीमतो क्रोधिनाम संवत्सरे उत्तरायणे शिशिरऋतौ माघमासे कृष्णपक्षे चतुर्थस्यां वासरः वासरस्थौ शुभवासरः वासरस्थौ सौम्यवाससंयुक्तायां शुभनक्षत्र शुभयोग शुभकर्णीय मंगलविशेषणविशिष्टायां सुप्रदितौ ममोपासमस्तदुर्दक्षे परमेश्वरमुद्यस्याम् हमारा को మంత్రులు 5 నిమిషాలు అవుతుంది కదా 5 నిమిషాలు అవుతుంది కదా ఒక 5 నిమిషాలు అవుతుంది కదా అన్న అవు పంతులు 3 నిమిషాలేగా 3 నిమిషాలేగా రాత్రి కూడా వెళ్ళకుండా పోయినాము 5 నిమిషాలు అవుతాయి ఏమవుతుంది
ఉన్నాయి తీసుకున్నారు చూడండి అక్కడ ఏమన్నా కవర్లో బుక్కులు ఎక్కడ ఉన్నాయరా మొత్తం తీసుకొని రా మొత్తం తీసుకురా అక్కడే ఉంది పేరు కాదు అక్కడ కంటే తీసుకురా చెప్పారు అయిందా స్వామి శ్రీ మహాగణాధిపదేవతాభ్యో నమః శ్రీ గురుభ్యో నమః ఓం హరి ఓం శుక్లాం వరదనం విష్ణుం సజవర్ణం చతుర్భుజం ప్రసన్నవదనం ధ్యాయే సర్వవిఘ్నోపశాంతయే అగజానన పద్మార్కం గజానన మహన్నిషమనేకదంతం భక్తానాం ఏకదంతముపాస్మహే మహాగణాధిపతయే నమః ఓం ప్రణవదేవి సరస్వతే వాధ్యే ప్రవాచనేవతీం దిహినామపిత్రయ్యవతం వాగ్దేవ్యే నమః గురుబ్రహ్మ గురువిష్ణు గురుదేవో మహేశ్వరః గురు సాక్షాత్ పరబ్రహ్మ తస్మై శ్రీ గురవే నమః దేవగురవేభ్యో నమః నమస్కారం సమర్పయామి వ్యాసాయ విష్ణురూపాయ వ్యాసరూపాయ విష్ణవే నమో వై బ్రహ్మణదయే వాసిష్ఠాయ నమో నమః కూజంతం రామ రామేతి మధురం మధురాక్షరం ఆరోగ్య కవితా శాఖాం వందే వాల్మీకి కోకిలం శృతి స్మృతి పురాణానామాలయం కరుణాలయం నమామి భగవత్పాదశంకరం లోకశంకరం ఆపదామగ్రహతారం దాతారం సర్వసంపదాం లోకాభిరామం శ్రీరామం భూయో భూయో నమామ్యహం మనోజపం మార్తతుల్యవేగం జితేంద్రియం మృతిమతాం వరిష్టం వాతాత్మజం వానరయోధముఖ్యం శ్రీరామదూతం శరసా నమామి శ్రీరాఘవం దశరథాత్మజమప్రమేయం జితాం పతేంద్రశుక్లాన్ వైరత్నదీపం ఆజానబాహమరవిందదళాయతాక్షం రామం నిశాచర వినాశకరం నమామి రామాయ రామభద్రాయ రామచంద్రాయ వేదసే రఘునాథాయ నాథాయ సీతాయ పదయే నమః శ్రీరామ రామ రామేతి రమే రామే మనోరమే సహస్రనామ తత్తుల్యం రామనామ వరానమే ఆపదమ్మప్రహతారం దాతారం సర్వసంపదాం లోకాభిరామం శ్రీరామం భూయో భూయో నమామ్యహం మనోజపం మార్తతుల్యవేగం జితేంద్రియం మృతిమతాం వరిష్టం వాతాత్మజం వానరయోధముఖ్యం శ్రీరామదూతం శరసా నమామి శ్రీరాఘవం దశరథాత్మజమప్రమేయం జితాం పతేంద్రశుక్లాన్ వైరత్నదీపం ఆజానబాహమరవిందదళాయతాక్షం రామం నిశాచర వినాశకరం నమామి రామాయ రామభద్రాయ రామచంద్రాయ వేదసే రఘునాథాయ నాథాయ సీతాయ పతయే నమః శ్రీరామ రామ రామేతి రమే రామే మనోరమే సహస్రనామ తత్తుల్యం రామనామ వరానమే వందే శంభుమాపతిం సురగురం వందే జగత్కారణం వందే పండకభూషణం మృగధరం వందే పశూనాం పతేం వందే సూర్యశశాంకవర్ణనయనం వందే ముకుంద ప్రియం వందే భక్తజనాశ్రయాంచ వరదం వందే శవం శంకరం
नारायण समारंभं शंकराचार्य मध्यमम् अस्मदाचार्य पर्यन्तं वन्दे गुरु परम्परम् श्री गुरुभ्यो नमः श्री महागणाधिपतये नमः प्रातः काल नमस्कारं समर्पयामि हरिः ओम् पवित्रः पवित्रो वा सर्वावस्थान् गतोऽपिवाम् यस्मरेत् पुण्डरीकाक्षं सभाजाभ्यन्तरस्तुतिः सर्वं स्तुतिः अग्निर्देवोपवा आयुर्दायिते योपवान् विष्णुर्वै श्रवणायैर्भवान् केशवाय स्वाहा नारायणाय स्वाहा माधवाय स्वाहा गोविन्दाय नमः विष्णवे नमः मधुसूदनाय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः संकर्षणाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः अनिरुद्धाय नमः पुरुषोत्तमाय नमः अधोक्षदाय नमः नारसिंहाय नमः अच्युताय नमः जनार्दनाय नमः उपेन्द्राय नमः हरये नमः श्रीकृष्णाय नमः श्रीकृष्ण परब्रह्म देवताभ्यो नमः ओम् उत्तिष्ठन्तु भूतपिशाचाः एतेषा भूमिपारकाः एतेषाम् अविरोधने ब्रह्मकर्म समारभे प्रणवस परब्रह्म ऋषिः परमात्मा देवतां गायत्री छन्दः प्राणायामविनियोगः ओम् भूः ओम् भुवः ओम् सुवः ओम् महः ओम् जनः ओम् तपः ओम् सत्यं दत्सः वितरवरेण्यं वर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओमापो ज्योतिरासो अमृतकं ब्रह्मा भूर्भवस्वरभोम भूर्भवस्वरभोम सुभाभ्यां शुभेशोपरि मुहूर्ते आद्य ब्रह्मणः द्वितीय प्रहरार्थे श्वेतपराः कल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बोद्वीपे भरतवर्षे भरतखण्डे अस्मिन् वर्तमानेन व्यवहारिकचान्तमानेन प्रभवादिहिं षष्टि संवत्सराणां मध्ये श्रीमतो क्रोधिनाम संवत्सरे उत्तरायणे शिशिरऋतौ माघमासे कृष्णपक्षे द्वादशीतिथि चतुर्दश्यां वासरः वासरस्तु शुभ सौम्यवास संयुक्तायां शुभनक्षत्र शुभयोग शुभकर्ण एवं गुणविशेषण विशिष्टायां शुभतिथौ अस्मिन् तिथीनां ब्राह्मणादि स्वर्णवर्णानां सर्वेषां भक्तजनां च व्याधिचोर दुर्भिक्ष अनावृक्ष राजपादादि सर्वोपतपसाञ्चक्तं राष्ट्रराजग्राम यजमान अर्चकाचार्य वाचिकवर्चार्यकाविवृद्धं धर्मपत्नी समेतस्य सह कुटुम्बानां क्षेमस्तरीधर्यवती वीर्याम् अभयायुरारोग्य धर्मार्थ चतुर्विध फल पुरुषार्थ सिद्धिरस्तु श्रीमहान् काशी विश्वनाथ स्वामी देवताभ्यो नमः प्रातः काल समये षोडशोपचार मला प्रश्नस्नान पंचामृताभिषेक एकवार रुद्राभिषेक पूजांच करिष्ये नमः असजमान्यां श्रीमहान् गोत्रोद्भवस्य श्रीमहान् गोत्रोद्भवस्य कमल गोत्रोद्भवस्य सस्यरेड्डी नामजै सह मौनिका नामजै सह वर्ष्णी नामजै सह साहस रेड्डी नामजै सह मोहन रेड्डी नामजै सह सह कुटुम्बानाम् असजमान्यां श्रीमहान् गोत्रोद्भवस्य चंडीश्वर गोत्रोद्भवस्य श्रीमहान् गोत्रोद्भवस्य चंडीश्वर गोत्रोद्भवस्य श्रीनिवास नामजै सह माधवी नामजै सह किरण नामजै सह राधाकृष्ण नामजै सह मलम नामजै सह सह कुटुम्बानाम् असजमान्यस्य श्रीमहान् गोत्रोद्भवस्य चंडीश्वर गोत्रोद्भवस्य अंजय नामजै सह यादव नामजै सह जंगई नामजै सह लक्ष्मी ममतानाथ नामजै सह सह कुटुम्बानाम् असजमान्यस्य श्रीमहान् गोत्रोद्भवस्य श्रीमहान् गोत्रोद्भवस्य कंडोल गोत्रोद्भवस्य प्रभाकरेड्डी नामजै सह ममता नामजै सह अश्वथ रेड्डी नामजै सह रक्षता नामजै सह दुष्यंत रेड्डी नामजै सह सह जगदांब नामजै सह सह कुटुम्बानाम् असजमान्यां श्रीमहान् गोत्रोद्भवस्य कलवेल गोत्रोद्भवस्य शंकर रेड्डी नामजै सह भाग्यलक्ष्मी नामजै सह माधवी नामजै सह उज्ज्वल रेड्डी नामजै सह सह कुटुम्बानाम् असजमान्यस्य श्रीमहान् गोत्रोद्भवस्य श्रीमहान् गोत्रोद्भवस्य करण गोत्रोद्भवस्य प्रभाकर रेड्डी नामजै सह स्वप्ना नामजै सह ऋतिका नामजै सह साई किरण रेड्डी नामजै सह सह कुटुम्बानाम् असजमान्यस्य श्रीमहान् गोत्रोद्भवस्य कौंडिन्य गोत्रोद्भवस्य कृष्णराज गौड़ नामजै सह पावनी नामजै सह कार्तिकेय नामजै सह कीर्तना नामजै सह नवमणिदीप नामजै सह सह कुटुम्बानाम् असजमान्यस्य श्रीमहान् गोत्रोद्भवस्य శ్రీశైలం ఉన్నాడు అక్కడ శ్రీశైలం పద్మమ్మ ఉన్నారా శ్రీమహాన్ సజమాన్యస్య శ్రీమహాన్ గోత్రోద్భవస్య అను శ్రీమహాన్ గోత్రోద్భవస్య అనుపాద గోత్రోద్భవస్య శ్రీశైలం రెడ్డి నామజై సహ పద్మా నామజై సహ శ్రీకాంత్ రెడ్డి నామజై సహ శ్రీ విద్యా నామజై సహ నృతిక్ రెడ్డి నామజై సహ
ऋतिका नामजी सह वेंकटरेड्डी नामजी सह स्वाति नामजी सह ऋत्विक रेड्डी नामजी सह दुर्विक रेड्डी नामजी सह सह कुटुंबानां असजमान्यस्य श्रीमहान् गोत्रोद्भवस्य आंधोल गोत्रोद्भवस्य एल्लै नामजी सह यादव नामजी सह नरागृतं गीता नामजी सह ऋग्वेद नामजी सह सह कुटुंबानां असजमान्यस्य श्रीमहान् गोत्रोद्भवस्य श्रीमहान् असजमान्यस्य श्रीमहान् गोत्रोद्भवस्य चंडीश्वर गोत्रोद्भवस्य महेंद्रन कुमरई नामजी सह रुकम नामजी सह महेंद्र नामजी सह बालामण नामजी सह निकिता नामजी सह मनीषा नामजी सह शिवसाई नामजी सह सह कुटुंबानां असजमान्यस्य श्रीमहान् गोत्रोद्भवस्य चंडीश्वर गोत्रोद्भवस्य वेंकटेश नामजी सह पद्मा नामजी सह शिव मनोहर नामजी सह जशवंत नामजी सह मलम नामजी सह सह कुटुंबानां क्षेमस्थैर्यधैर्य वीर्याभयारोग्य धर्मार्थ छत्रपित फल पुरुषार्थ सिद्धिरस्तु काशी विश्वनाथानुग्रह प्रसाद सिद्ध्यर्थेन यथाशक्ति प्रातः काल षोडशोपचार पूजां च करिष्ये नमः प्रथमे कलशाराधनं कृत्वा कलशस्य गन्ध पुष्पाक्षतैरभ्यस्यां सन्नो मित्र संवरणः सन्नो भवत्पर्यमा सन्न इन्द्रो बृहस्पतिः सन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायों ममेव प्रत्यक्षं ब्रह्मासि ममेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्महामवतौ तद्भक्तारमवतौ अवतमाम् अवतभक्तारम् ओम शान्ति शान्ति शान्तिः गंगे चमणे चैव गोदावरी सरस्वती नर्मदा सिंधु कावेरी जलेश्वर सन्निधिं गुरोः सप्तनदी देवताभ्यो नमः प्रथमे कलशोदकेन सम्प्रोक्षान् देवानां सम्प्रोक्षान् आत्मानां सम्प्रोक्षान् पूज्यद्रव्याणि सम्प्रोक्षान् परिसरान् सम्प्रोक्षान् शेषजलान् विसृज्य प्रथमे इति यथाशक्ति आवरणार्चनां च करिष्ये नमः ऐं ह्रीं श्रीं ओम घंटायां ब्रह्मणमावाहयामि श्रीमहान् महागणाधिपति देवता नमस्कारान् च करिष्ये नमः महागणपति देवताभ्यो नमः ओम गणानां त्वा गणपतिगं ववामहें कविं कवीनाम् उपमस्रवस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदाम् आनस्मन्मन्नोदभिषेदसाधनं महागणाधिपतये नमः नमो प्रातपतये नमः गणपतये नमः प्रपदपतये नमस्ते हस्तलम्बोदराय एकदन्ताय विघ्नविनाशने शिवसुताय श्रीवरदमूर्तये नमो नमः श्री महागणपति देवताभ्यो नमः प्रातःकाल नमस्कारं समर्पयामि श्री महाउमामहेश्वर स्वामी देवताभ्यो नमः नमो हिरण्यवर्णाय हिरण्यरूपाय हिरण्यपतये उमापतये वसुपतये नमो नमः वृतकं सत्यं ब्रह्मा पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः ईशान सर्वविद्यानां ईश्वरः सर्वभूतानां ब्रह्माधिपति ब्रह्मणोऽधिपति ब्रह्मासि भौमे अस्तु सदा शुभों सज्जो जातं प्रपज्यामि सज्जो जाताय वै नमो नमः भवे भवेनादि भवे भवस्पमां भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमः रुद्राय नमः कालाय नमः कलविक्रणाय नमो बलाय नमः फलप्रदराय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः अघोरेभ्यो घोरेभ्यो घोरघोरधरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तरुद्ररूपेभ्यः ईशान सर्वविद्यानां ईश्वरः सर्वभूतानां ब्रह्माधिपति ब्रह्मणोऽधिपति ब्रह्मा शिवो मे अस्तु सदा शिवों ओम नमः शिवाय इति बीजं शिवतराय इति शक्तिः महादेवाय इति कीलकं साम्ब सदा शिव प्रसाद सिद्ध्यर्थे जपे विनियोगः काशी विश्वनाथ स्वामी देवताभ्यो नमः आवाहयामि आसनं समर्पयामि हस्तयोः अर्घ्यं समर्पयामि पादयोः पाद्यं समर्पयामि मुखे आचमनीयं समर्पयामि श्री महाउमामहेश्वर स्वामी देवताभ्यो नमः नवरत्नमय सुवर्ण सिंहासनं समर्पयामि सिंहासनार्थे अक्षतपुष्पाणि निधायामि श्री काशी विश्वनाथ स्वामी देवताभ्यो नमः सुप्रैतो सुप्रसन्नप्रदाभवन्तः चण्डीश्वर वरप्रसाद सिद्ध्यर्थेन यथाशक्ति पूर्ण निर्माल्यान् विसर्जनं कृत्वा आवरणार्चनां च करिष्ये ऐं ह्रीं श्रीं ओम घण्टायां ब्राह्मणमावाहयामि पुष्पेषु बिल्वदलेश सदाशिवमावाहयामि गन्धे पृथिवीमावाहयामि तैले पितृमावाहयामि भस्मे त्रैम्बकमावाहयामि नागाभरणे शेषमावाहयामि रुद्राक्षमलयां रुद्रमावाहयामि चत्रे चन्द्रमावाहयामि चामरसवायुमावाहयामि वेर्यां वृषभमावाहयामि आदर्शनिसाग्रमावाहयामि पादयोः अमरमावाहयामि गणिकार्के शास्त्रसमावाहयामि परिकार्के शमगणामावाहयामि ऐं क्लीं श्रीं ओम आधारशक्त्यै नमः पार्थिवाहनाय नमः
वग्नदन्ताय नमः कुण्डलीपुस्तकाय नमः मूलाप्रकृत्यै नमः मृच्चाय नमः कूर्माय नमः वराहाय नमः अष्टनागेभ्यो नमः अष्टदिग्बालकेभ्यो नमः पृथ्वीमण्डलाय नमः प्राग्दिग्द्वारद्वारस्य नमः शङ्करदये नमः पद्मनदये नमः सप्तसागरेभ्यो नमः रत्नदीपाय नमः कैलासगिरये नमः तत्रमानससरोवराय नमः गङ्गानदीमहानेभ्यो नमः सर्वकनाशनाय नमः नवरत्नप्राकाराय नमः तन्मध्ये अखण्डबिल्ववाटिकाय नमः तन्मध्ये चिन्तामणि गृहराजाय नमः गं गणपतये नमः दुम दुर्गाय नमः संसरस्पत्यै नमः श्री महान काशी विश्वनाथ स्वामी देवताभ्यो नमः प्रातः काले यदाशक्ति पूर्णमला प्रश्नस्नानं च करिष्ये इति प्रातः काल समये आवरणार्चनां च करिष्ये उपरे श्री महान काशी विश्वनाथ स्वामी देवताभ्यो नमः शुद्धोदक स्नानम् आपोहिष्टामयो भवः सानवोर्ध्वे ददातना महेरणाय चक्षसे योगस्य पदमोरसः तस्य वादीते अनः उषितिरवमात्रः तस्मा अरङ्गमामवोय सक्षयाहि चिन्विताः अभोजनीयताश्चरः पूर्णशुद्धोदकस्नानं समर्पयामि शुद्धोदकस्नानानन्तरे काशी विश्वनाथ स्वामी देवताभ्यो नमः सुप्रैतो सुप्रसन्नवरदा भवन्तो हर्पवन्तरः काशी विश्वनाथ स्वामी देवताभ्यो नमः आप्यायस्वदमेकतें विश्वधस्वमृष्णियम् भवावाजे स्वसंगते अप्सरे सोमः पर्वेतों अंतर्विश्वाणवेषदा अग्निञ्च विश्वसोममापच विश्वभेषदीं गौरी विमाय सलिलाण दक्षते कपते द्वपते सा च दशपथें अष्टापदेन पपते भूभुषें सहस्राक्षरा परमे व्योमन्नं क्षीरेण स्थापयामि क्षीरस्नानानन्तरे शुद्धोदकस्नानं समर्पयामि दधिग्राभण्णो शुद्धोदकस्नानम् उपरे दधिग्राभण्णो आकाशकं दिष्णो महालस्वच्छभाजनः परमिनो मुखाकृतं प्राण आयकं सितार्चितं दध्नान् स्थापयामि दधिस्नानानन्तरे शुद्धोदकस्नानं समर्पयामि दधिस्नानानन्तरे शुद्धोदकस्नानं समर्पयामि शुक्रमसि ज्योतिरस्य तेजोसदेवोपसवितोत्पन्नात्मच्चित्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः आढ्येन स्थापयामि आज्यस्नानानन्तरे शुद्धोदकस्नानं समर्पयामि आज्यस्नानानन्तरे शुद्धोदकस्नानं समर्पयामि उपरे श्रीमान काशी विश्वनाथ स्वामी देवताभ्यो नमः मधुवातारुताहिते मधोक्षरन्ति सिन्धवः माध्वीर्न सन्धोषते मधुदक्तमतोषते मधुधार्पार्चपगम्रजः मधुज्झोरस्तु नः पिता मदमागं हस्तु सूर्यः माध्वीर्कापो भवन्तनः मधुनां स्नापयामि मधुस्नानानन्तरे शुद्धोदकस्नानं समर्पयामि मधुस्नानानन्तरे शुद्धोदकस्नानं समर्पयामि शुद्धोदकस्नानानन्तरे श्रीमान काशी विश्वनाथ स्वामिने नमः स्वाधस्वपसदिव्याय जन्मने स्वाद्रेन्द्राय स्वावीतनाम्ने स्वाद्रिमित्राय वृणाय वाहिवे बृहस्पतये मदमागं हदाभ्यः सक्करयान् स्नापयामि सक्करस्नानानन्तरे शुद्धोदकस्नानं सक्करस्नानानन्तरे शुद्धोदकस्नानं समर्पयामि शुद्धोदकस्नानानन्तरे श्रीमान काशी विश्वनाथ स्वामी देवताभ्यो नमः शुद्धोदकस्नानानन्तरे या फलनेर्याम् अपला पुष्पाया च पुष्पिणीः बृहस्पति प्रचोदास्तानो मुञ्चत्पाठ्यभगम्रजः यथाविधि फलोदकेन समर्पयामि फलपञ्चामृतस्नानानन्तरे शुद्धोदकस्नानं फलपञ्चामृतस्नानानन्तरे शुद्धोदकस्नानं समर्पयामि आपोहिष्टामयो भवः स्थानवोर्जे ददातना महेरणाय चक्षसेन् योपस्य पदमोरसः तसवाजेदे अनः उषितिरवमात्रः तस्मारङ्गमाभवों यस्सक्षयाहि चिन्विताः आपोजनीयताश्चरः काशी विश्वनाथ स्वामी देवताभ्यो नमः पूर्णशुद्धोदकस्नानं समर्पयामि
12 కొబ్బరికాయలు కొట్టండి. రాయి పక్కన చూడండి. రాక్షసీర్షా పురుష సహస్రాక్ష సహస్రపాతం సభూమిం విశ్వతో ఋత్వాన్ అత్యతిష్టదశాంగలం పురుష ఏవేదగం సర్వం యద్భూతం యచ్చపవ్యం తాంహృదత్వశేషానః యదన్నేన ద్రోహతే ఏతావాన్ సమహిమా అతోజ్జాయాగుచ్చ పురుషః పాదోస్య విశ్వాభూతాని త్రిపాదస్య అమృతం దివేం త్రిపాదూర్ధ్వపదై పురుషః పాదోస్యేహ భవాత్ పునః తతో విశ్వం వ్యక్రామత్. या फलनेर्याः फला पुष्पाया च पुष्पणेः बृहस्पति प्रतोदास्तानहमुञ्चत्पार्थवगं रजः यथाविधि फलोदकेनं समर्पयामि. फलपञ्चामृतस्नानानन्तरे शुद्धोदकस्नानं फलपञ्चामृतस्नानानन्तरे शुद्धोदकस्नानं समर्पयामि. श्रीमहान् काशी विश्वनाथ स्वामी देवताभ्यो नमः. सुप्रैतो सुप्रसन्नवरदा भवन्तो भवन्तु नः. सहस्रशीर्षः पुरुषः सहस्राक्ष सहस्रपातं अत्यतिष्ठद्दशाङ्गुलं पुरुष एवेदकं सर्वं यद्भूतं यत्सभव्यम् उतामृतत्वस्येषानः यदन्नेन तिरोहति एतावानस्य महिमा. एतावानस्य महिमा अतोज्जायागच्छ पूरुषः पादोऽस्य विश्वभूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्व उदयः पुरुषः पादोऽस्येह भवात् पुनः ततो विश्वं व्यक्रामत्. पाशनानशने अभि तस्मात् विराडजायत विराजो अधिपूरुषः स जातो अत्यरिच्यत पश्चाद्भूमिमतो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो अस्यासीदाज्यं ग्रीष्म इस्म शरद्रविः सप्तास्यासन् परिधयः त्रिसप्तसमिधः कृताः देवा यज्ञं तन्वानाः अबध्नं पुरुषं पशुं तं यज्ञं बर्हिषि प्रौक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्यार्षयश्चये तस्मात् यज्ञात् सर्वहुतः संहृतं पृषदाज्यं पशोरुक्तागश्चक्रे वा यज्ञान् आरण्यान् ग्राम्याश्रये तस्मात् यज्ञात् सर्वहुतः ऋषक्रामानि जग्निरे छन्दागुंसि जग्निरे तस्मात् यदुस्तस्मादजायत तस्मादश्वा अजायन्त ये केचो भयागतः गावो अजग्निरे तस्मात् जाता अजावयः यत्पुरुषं यदधुः प्रतिभाव्यकल्पयन् मुखं किमस्य कौ बाहु बाहूरोपादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यकृतः ऊरु ततस्य यद्वैश्यः पद्यागुं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षो सूर्यो अजायत मुखादिन्द्रविता गुणित प्राणाद्वाजुरजायत आसीदन्तरिक्षं शीर्ष्णौद्यौ समवर्तत पद्यांभूमिर्दिशश्रोत्रात् तथा लोकागुम् अकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु वाणि विचित्य धीरः नामानि कृत्वा भिवदनियदास्ते धाता पुरस्ताद्यमुदा जहार शक्रः प्रविद्वान् प्रतिदश्चतस्रः तमेवं विद्वान् अमृतैः भवति
नान्यस्पन्था विद्यते जनाय प्रजापतिस्तरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिम् मरीचीनां पदमिच्छन्ति वेदसः यो देवेभ्य आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो ऋचाय ब्राह्मये ऋचं ब्राह्मं जनयन्तः देवा अग्रे तदब्रुवन् यस्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वते ह्रीष्यते लक्ष्मीश्च पत्न्योः अहोरात्रे पार्श्वे ओम गणानां गणपतिं ममामहिं गविं गवीनाम् उपवस्रवस्तवम् ज्येष्ठराजं ब्रह्मणस्पदः नस्पण्मन्नोदभिसैदसादनं महागणाधिपतये नमः। ओम संच मे मयच मे प्रियंच मे न कामच मे सौमनसश्च मे भद्रंच मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगच्च मे द्रविणञ्च मे यन्ताच मे दत्ताच मे क्षेमच्च मे धृतच्च मे विस्पञ्च मे महच्च मे संविच्च मे ज्ञात्रञ्च मे सोच्च मे प्रचोच्च मे चीरञ्च मे लयच्च प्रतञ्च मे भृतञ्च मे यक्ष्मञ्च मे नामयच्च मे जीवासश्च मे दीर्घायुष्मञ्च मे नमित्रञ्च मे भयञ्च मे शुभञ्च मे शैरञ्च मे शोषाच मे सुधिरञ्च मे। ओम शान्ति शान्ति शान्तिः। ओम नमो भगवते रुद्राय। ओम नमस्ते रुद्रमन्यमकुतो तैषभे नमः। नमस्ते हस्तधन्वने बाहुभ्यां तदे नमः। यातकिषु च पदमाशिवं बभोपदेतनः शिवासरभ्या यातपदया नो रुद्रं हृदयां याते रुद्रशिवातनोरघोरा पापकासनीं दयान् हस्तनवासन्तमया गिरिशन्तापि चाकसेः यामि शङ्गिरिशन्तहस्ते बिभर्षस्तभे शिवां गिरिददां गुरुमाभिगुंसे पुरुषं जगतं शिवेन वचसा गिरिसाक्षावदांसें यदाह सर्वमित्यगत यक्ष्मगं सुमना असतं मध्यवोचतधिभक्ता प्रथमो दैव्योऽभिषेकं महे पुच्छ सर्वाञ्जम्पयन् सर्वात्सयातदान्यः असविः साम्रो अरुणपतपप्रोसुमङ्गलः एते मागं रुद्रा अपितो चक्षुस्मिता सहस्रसो वैशाखं वेडयेमहे असवयो असर्पजनीरग्रीवाभिलोहितः उदैनं गोपाहतसन्नतृसन्नदार्जः उदैनं विश्वाभूतानिं ततृष्वारुणयातनः नमो अस्त्वनीलग्रीवाय सहस्राक्षाय मेदुषेः ततो ये अस्य सर्पानो हन्तेभ्योऽकर नमः प्रमञ्चतन्मनस्वो भवयोराग्निहोर्जाम् यातदेहस्तहिषमपरातापगवोपपाम् अवदत्वगं सहस्राक्षसतेषधेम् निजेर्यजन्याणामुखास्यभोनसमनाभव विद्युन्तनकवर्तिनो विशल्यो बाणवागुम्बुताम् अने सन्नसे प्रभ आपुरसनिशङ्गतेः या देहे तन्मेढष्टमहस्ते बभोपदेतनः तयास्मान् विस्पदक्मया वरध्वजाम् नमस्ते अस्वाहदानाय तथाय तृप्नवे उभाभ्यामतदे नमो बाहुभ्यां दवदन्मने परिते तन्मनो हेतरस्मान् ऋणक्तभिस्पदः अधो एकदस्तपारे अस्मिन् हिदेहितं शम्भवे नमः। नमस्ते हस्तभगवन् विश्वेश्वराय महादेवाय त्रयम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। नमो हिरण्यवाहवे सेनान्ये दुसाञ्जपतये नमो नमरुक्षेभ्यो हरिकेशेभ्यो पशूनां पतये नमो नमः सर्पञ्जराय त्रिषेमते पतेनां पतये नमो नमः विद्याधिनीनां पतये नमो नमः हरिकेशायोपवीतने पुत्राणां पतये नमो नमः भवसे चे जगतां पतये नमो नमः रुद्राय तथा विने क्षेत्राणां पतये नमो नमः सूतायाञ्चायवनानां पतये नमो नमः रोहिताय सपतये वृक्षाणां पतये नमो नमः मन्त्रणे वाणिजाय कक्षाणां पतये नमो नमः भवन्तये वाजवटुधाय औषधीनां पतये नमो नमः पुच्चेर्कोषाय ग्रन्थयते पत्तीनां पतये नमो नमः कृष्णपीताहितापते सत्त्वनां पतये नमः नमः सहमानाय व्याधिनः व्याधिनीनां पतये नमो नमः गगुवाय निषङ्गणे सेनानां पतये नमो नमः निषङ्गणे श्रीपते तस्कराणां पतये नमो नमो वज्यते परिवञ्चते स्थायूनां पतये नमो नमः निधेरवे परचराय अरण्यानां पतये नमो नमः त्रिकायुज्योतिकागं सत्यो मुचुधां पतये नमो नमः सिमभ्यो दण्डं जनभ्य प्रकृन्तानां पतये नमो नमः उच्चैषणे गिरिधराय कुलञ्चानां पतये नमो नमः ईशमभ्यो तन्वागृभ्य तमो नमो नमः आतन्भानेभ्य प्रतिददानेभ्य तमो नमो नमः आयुषभ्यो दृतभ्य तमो नमो नमः स्मभ्यो विद्यभ्य तमो नमो नमः आसीनेभ्य दयानेभ्य तमो नमो नमः स्मभ्यो जाग्रभ्य तमो नमो नमः तिष्ठभ्यो दाभभ्य तमो नमो नमः समाभ्य समापतिभ्य तमो नमो नमः अस्तेभ्यो अस्मपतिभ्य तमो नमः
नमः व्याधिनीभ्यो विविध्यन्तेभ्यो नमो नमः गुणाभ्युद्रगमादेभ्यो नमो नमः गुरुप्रपदेभ्यो नमो नमो प्रातेभ्यो पुरातपदेभ्यो नमो नमो गणेभ्यो गणपतिभ्यो नमो नमो विरूपेभ्यो विस्वरूपेभ्यो नमो नमो माभ्यः क्षुल्लकेभ्यो नमो नमो रदिभ्यो रदेभ्यो नमो नमो रदेभ्यो प्रथमदिभ्यो नमो नमः सेनाभ्यसेनानिभ्यो नमो नमः क्षत्रभ्यो नमो नमः क्षत्रभ्योर्धकारेभ्यो नमो नमः कुलालेभ्यो कर्मालेभ्यो नमो नमः पुञ्जितेभ्यो विशालेभ्यो नमो नमः इतिग्रभ्यो तन्वाग्रभ्यो नमो नमः प्रमेयभ्यो स्वनेभ्यो नमो नमः स्वभ्यस्पतिभ्यो नमः नमो भवाय रुद्राय नमः सर्वाय वसुपतये नमो नीलगिरिवाय सुकृतिपत्याय नमः कमलजने युक्तकेशाय काय सततन्मने नमो गिरिसाय दिव्यविग्रहाय नमो मेरुतमाय तेजपदे नमो अस्ताजितवामनाय वर्जयसे नमो भृगाय समृद्धने नमो अग्रयाय प्रथमाय नमः आश्वेशाय नमः सैद्रियाय देव्याय चावस्पन्याय नमः स्वसस्याय दीप्ताय च नमो ज्येष्ठाय कनिष्ठाय नमः पूर्वजाय च अपरजाय नमो मध्यमाय च विकल्पाय नमो जगन्याय च बुद्धियाय च नमः सोऽभ्याय च प्रतिदव्याय नमो याव्याय च क्षेम्याय नमो गुरुपर्याय च कल्याय नमः सोऽभ्याय च अवसान्याय च मण्याय च गच्छाय नमः श्रवाय च प्रतिश्रवाय नमः आश्रयनाय च सुरदाय नमः सूराय च विघ्नते च सुपरोधने च नमो बिल्वने च कवचने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय नमो दृष्टवे च प्रमथाय नमो दूताय च प्रहिताय च नमो निषङ्गणे च देवते च नमस्ते निजवे च युतने च नमः स्पायिताय च सुधन्मने च नमः सुध्याय च वज्राय च वक्कार्याय च नीत्याय च सुसरस्याय च नमो नाज्याय च वैसन्ताय च नमः कूप्याय च वर्चाय च नमो वर्चाय च वर्चाय च नमो मेघाय च विद्युत्याय च नमः इन्द्रियाय च तप्याय च नमो वाचाय च रेष्म्याय च नमो वास्तव्याय च वास्तवाय च नमः सोमाय च रुद्राय च नमः साम्राय च अरुणाय च नमः संगाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वदाय च दूरे वदाय च नमो अन्तरे च हरीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च सकतराय च नमः तीर्थाय च कूल्याय च नमः पार्याय च वार्याय च नमः प्रकरणाय च तरणाय च नमः कार्याय च राज्याय च नमः सत्याय च मेन्याय च नमः सिगत्याय च प्रभाष्याय च नमः हिरण्याय च प्रपच्चाय च नमः किंजलाय च क्षयिनाय च नमः कवर्धने च प्लस्तये च नमो घोषाय च गृह्याय च नमः तल्प्याय च गेह्याय च नमः काचाय च गणपरेताय च नमो अर्धव्याय च नवेशाय च नमः पाल्गुं सव्याय च रथ्याय च नमः सृज्याय च रज्याय च नमो लोक्याय च ओलम्प्याय च नमो भूम्याय च धूम्याय च नमः पर्णाय च पर्णसेयाय च नमो भगुरमाणाय च विघ्नवे नमः आख्यते च प्रकटते च नमो वज्रकेभ्यो देवानागं हृदयेभ्यो दक्षिणकेभ्यो नमो विजन्मत्येभ्यो नमः निरातेभ्यो नमामि वज्रेभ्यः ग्रामेहं तदस्पदे दरिद्रनीललोहिता येषां पुरुषाणां येषां पशूनां मा वेर्मा रोमो येषां किञ्चनमावते यादे रुद्रस्य पातनो शिवा विस्वाह वेषतीं शिवा रुद्रस्य वेषतीं तया नो मृडजीवसे इमागं रुद्राय तपसे कवर्तिने क्षयतीराय प्रवरामहे मतें विदाश समसत्वपदे तदस्पदे विष्णुं पुष्टं ग्रामे अस्मिन्ननातरम् मृडानो रुद्रो धनो मे सुकृतिक्षयतीराय नमसा विदेवते यचम जयोत्तमनराय देवता सदस्यामतमरुद्र प्रणीतों मानो महान्तमतमानो अनन्तमानो भुक्षन्तमसमानभुक्षतम् मानवती पितरमोतमातरं प्रियामानस्तनवो रुद्ररीर्षः मानस्तोकेतन ये मानः युष्यमानो घोषमानो अस्पैतैर्षः वीरान्मानो रुद्रमामितो वदीन कविस्मन्तो नमसा विदेमते आराते गोग्नबुधपौरुषज्ञे क्षयद्धीराय सुन्दमस्मैते अस्तु रक्षाजनो हजते भगवन्यराजनसन्मयश्च देवकाः स्वयि कृतङ्गन्तस्तं युवानुप्रकन्नवेमवदहग्नमग्रम् मृडाचरित्रे रुद्रस्तमानो अन्यन्ते अस्मन्निव मधुसेनाः परिणो रुद्रस्य हेतृणक्यपरित्वजेतसतुर्मजनकायोः अवस्थिरा भगवन्मनुष्पवीत्वदोषायतनयाय मृडया मेढुचमसमुदमस्योनसमना भव परमे वृक्ष आहितमिदाय कृत्यं वसानमाचर पिनाकं विप्रदागहेम् विकृतिदविलोहित नमस्ते अस्तु भगवः यास्ते सहस्रकं योतयोन्योमस्मन्निवमस्तुताः सहस्राणि सहस्रदा बहवोस्तव हेतयः
तासामीचानोपगपराचीनः मुखाकृतिं सहस्राणि सहस्रतो ये रुद्राधिभूयाम् तेषागं सहस्रयोजने पतन्मानि तन्मसेन् अस्मिन् महज्जर्णवेन्दरिक्षे भवादीम् नीलग्रीवासचिकण्ठा सर्वादहर्षमाचराः नीलग्रीवासचिकण्ठादिवगं रुद्रापवस्त्रिताः ये वृक्षेषु तस्मिञ्जरा नीलग्रीवा विलोहितः ये भूतानामधिपतयो विशिकासकवर्धिनः ये अन्येषु विविध्यन्ति मा तेषु भवतो जनान् ये वदां विपतिरक्षक वैलपुदायब्जुतः ये तीर्थानि प्रचरन्तस्य काभिन्दोऽधिशकिनः ये एतावन्तस्य भूयागं तस्य दिशो रुद्राभितस्तेन् तेषागं सहस्रयोजने वदन्मानि जन्मसेन् नमो रुद्रेभ्यो ये पृथिव्यां ये अन्तरिक्षे ये रामं नमो वर्षमिषमस्तेभ्यो दशप्राचे दश दक्षिणा दशप्रदे चेतसोर्धे चेतसोर्वास्तेभ्यो नमस्ते नो प्रणयन्तो त्वेहं तिष्ठो यस्य नो द्वेषितं भोजं मे ददामि त्रैलोक्यविदामहे सुगन्धिः पुष्टिवर्धनम् उर्वार्कमिव बन्धनान् वृक्षोर्मुक्षे यमामृताः यो रुद्रो अग्न्यो यस्य यवोर्धवीशयो रुद्रो विश्वाभुवना विवेद तस्मै रुद्राय नमो अस्तु तमुष्टिः यशस्पृशधन्वाणियो विश्वक्सेदेवेशस्य यक्ष्वामहेसो मनसाय रुद्रं नमो देवपुत्रं दुवस्य अयमे हस्तोर भगवान् अयमे भगवतरः अयमे विश्ववेदयोगिकं विवर्धनः ये शास्त्रमयितं भासामृत्योर्मृत्याय हन्तवे तान् यज्ञसमाया सर्वान् वयजामहे मृच्छवे स्वाहा मृच्छवे स्वाहा ओम नमो भगवते रुद्राय विष्णवे मृत्युर्मे पाहि प्राणानां पुरन्दर सुरुद्रो मां विशान्तकः तेनानीनाः व्याह्यस्व सदा शुभोम् ओम शान्ति शान्ति शान्तिः श्री गुरुभ्यो नमः ओम हरिः ओम अद्दिहेसि गन्धं पेट्टेण्ड् स्म अज्ञा विष्णु सजोषसेमा वर्धन्तवाङ्गिरः जुम्नैर्वादे विरागतम् वाजसमे व्रतवचमे वयसचमे व्रतसचमे दीदचमे कृतचमे स्वरचमे श्लोकचमे श्रावचमे श्रुतचमे ज्योतिचमे स्वचमे प्राणचमे पानचमे व्यानचमे सूचमे चिन्तञ्चमादीतञ्चमे वाक्चमे मनोचमे चक्षुस्तमे स्तोत्रञ्चमे चक्षुस्तमे बलञ्चमभोजस्तमे सहस्रमायुच्चमे जराचमात्माचमे तरोचमे सन्मचमे वर्मचमे गाणिचमे स्थाणिचमे परोगं तचमे शरीराणिचमे जैतञ्जमादिपत्यञ्चमे मन्युचमे पामचमे मचमे पच्चमे जयमाचमे महिमाचमे परिमाचमे प्रतिमाचमे वर्ष्माचमे द्राहुयाचमे वृत्तञ्चमे वृत्तचमे सज्जञ्चमे श्रद्धाचमे जगच्चमे तनञ्चमे क्रीडाचमे महोदाचमे जातञ्चमे जनिष्ठमानञ्चमे सोक्तचमे सुरतचमे वित्तञ्चमे वेञ्चमे भूतञ्चमे भविष्यञ्चमे सुगञ्चमे सुपदञ्चमरुद्धञ्चमे क्लृप्तञ्चमे क्लृप्तिञ्चमे सुपदिच्चमे सञ्चमे मयच्चमे प्रियञ्चमे कामच्चमे कामच्चमे सौमनसच्चमे भद्रञ्चमे त्रैजच्चमे पद्यच्चमे नितच्चमे पगच्चमे त्रिविडिच्चमे यन्ताचमे दत्ताचमे क्षेमञ्चमे धृतच्चमे विद्मञ्चमे महच्चमे संविच्चमे ज्ञातञ्चमे सूच्चमे प्रसूच्चमे धीरञ्चमे लयच्चमरुतञ्चमे मृतञ्चमे युग्मञ्चमे नामयच्चमे जीवात्मञ्चमे दीर्घायुग्मञ्चमे नमित्रञ्चमे पयञ्चमे सुगञ्चमे शैलञ्चमे शोषाचमे सुजनञ्चमे ऊर्जमे क्रोधताचमे पयच्चमे रसच्चमे कृतचमे पतचमे शक्तिचमे सवेदचमे कृतचमे वृषच्चमे जैत्रञ्चमे उद्विज्यञ्चमे रयच्चमे रायिच्चमे पुष्टिच्चमे पुष्टिच्चमे विभुतमे प्रभुतमे भौतमे भोजिच्चमे पौर्णञ्चमे पूर्णधरञ्चमे कृतच्चमे गोयवाचमे नञ्चमे कृच्चमे व्रीहयाचमे यवाचमे आशाचमे जलाचमे भोगाचमे कल्पाचमे गोधूमाचमे मसुराचमे प्रियङ्गवच्चमे नवच्चमे श्यामकाचमे नीवाराचमे अस्माचमे मृत्तिकाचमे गिरियाचमे पर्वताचमे जिगदाचमे वनस्पतयच्चमे हिरण्यचमे यशच्चमे सैतञ्चमे क्रमुच्चमे सामञ्चमे लोहञ्चमे अग्निच्चमे आपच्चमे भीरदच्चमवोषधयच्चमे ग्राम्याचमे बसवाहरण्याच यज्ञेन कल्पतां वित्तञ्चमे वित्तच्चमे भूतच्चमे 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 वसतमे पत्तच्चमे स्वामी आई टेकड़गे सेंड గంధం దాంట్లోకేసి మూసి పెట్టేసేయండి డబ్బాలు ఎక్కేసాయి గంధం డబ్బా ఎక్కడ చూడండి గంధం డబ్బాలు వేసి మూత వేసి పక్కన పెట్టేయండి
अगुंसुष्टमे रश्मिष्टमे दाभ्यष्टमे लक्ष्मीपागुंसुष्टमेन्द्र यामष्टमे इन्द्रवायमष्टमे मैत्रावरुणष्टमे आश्विनष्टमे प्रतिप्रस्थानष्टमे शुक्रष्टमे मन्तेतम आश्रयणष्टमे वैश्वदेवष्टमे मरुत्वदीयाष्टमे महेन्द्रष्टमे सावित्रष्टमे सारस्वतष्टमे पौष्णष्टमे पादीपदष्टमे आर्योजनष्टमे इत्मष्टमे परिहिष्टमे वेदिष्टमे दृष्टयाष्टमे धृताष्टमे चामाष्टमे ग्रामाणाष्टमे उपरवाचमे दिशगुणेचमे द्रोणकलसच्चमे वायुव्यानचमे बोधवृच्चम आदवनीयच्चम आग्नेन्द्रच्चमे हविर्धानच्चमे गृहच्चमे सदच्चमे पूरोडासाचमे वसुदाचमे वहुर्दच्चमे स्वगाकारच्चमे उत्कृष्टमे रश्मिष्टमे दाभ्यष्टमे स्वागुंसुष्टमेन्द्र यामष्टमे इन्द्रवायमष्टमे मैत्रावरुणष्टमे आश्विनष्टमे प्रतिप्रस्थानष्टमे शुक्रष्टमे मन्थेतम आश्रयणष्टमे वैश्वदेवष्टमे ध्रुवष्टमे मैत्रावरुणष्टमे आग्नेन्द्रष्टमे माहेन्द्रष्टमे सावित्रष्टमे सारस्वतष्टमे पौष्णष्टमे पाद्नीवष्टमे आर्योधनष्टमे అక్కడే పెట్టండి కావాలా गर्भातमे पश्चातमे द्रवीतमे द्रवीतमे दिच्चवाटमे दिच्चोहितमे पंचावीतमे पंचावीतमे द्रवस्तमे द्रवस्तमे तुर्यवाटमे तुर्योहितमे पंचातमे पंचोतमे भुक्तातमे वसातमे रुटवचमे वेहंतमे नन्वांतमे तेन समायरये अमाक्षे मापे सालंकारं చేసుకోండి ध्यानो यज्ञेन कल्पतां जठर यज्ञेन कल्पतां स्तोत्रं यज्ञेन कल्पतां मनो यज्ञेन कल्पतां वाक् यज्ञेन कल्पतां आत्मा यज्ञेन कल्पतां यज्ञो यज्ञेन कल्पतां एकादशमे त्रयस्तमे पंचदशमे सप्तदशमे नवदशमे एकादशदशमे त्रयोदशदशमे पंचदशदशमे सप्तदशदशमे नवदशदशमे एकविंशतिदशमे त्रयोविंशतिदशमे पंचविंशतिदशमे सप्तविंशतिदशमे नवविंशतिदशमे एकत्रिंशतिदशमे त्रयोविंशतिदशमे चतुर्दशमे अष्टादशमे द्वादशमे षोडशमे विंशतिदशमे चतुर्विंशतिदशमे हस्ताविंशतिदशमे द्वात्रिंशतिदशमे षट्त्रिंशतिदशमे चत्वारिंशतिदशमे चतुर्चत्वारिंशतिदशमे अष्टाचत्वारिंशतिदशमे च प्रसवतमिदच्च कृतच्च समस्तमोढच्च वतिहिससाञ्च साञ्जायनच्च पवनच्च पवनच्चाधिपतिच्च ओम इडादेव हरमदरे यज्ञेन बृहस्पतिर्गामदानीं सकं सस्मिष्मे देवां सुउग्गवाच हरदिविमातर्मामाहिगं चेरमदमनिषे मदजनिषे मदवक्षामे मदवदिष्यामि मदमदें देवेभ्यो वाचमुच्चासकं सुरस्रोषेण्यां मनुष्येभ्यस्तम्मा देवा अवन्तु शोभायै पितरो नमधन्तम् ओम शान्ति शान्ति शान्तिः श्री गुरुभ्यो नमः ओम हरिः ओम అన్నయ్య కొంచెం దీపంలోకి వేసుకోండి అమ్మా. నేను పెట్టినట్లా ఇందా ప్రకన్న
మామూలు చిన్న బొట్టు పెట్టండి స్వామి. కొంచెం పెట్టండి స్వామి, ఎక్కడ ఒక బొట్టు పెట్టండి చాలు. పెద్దదండి పెద్దది, చాలా పెద్దది ఉంది. అందులో 10 నిమిషాలు లేదని లేదన్నా, 10 నిమిషాలు లేదని తాపీగా చేసుకోండి సార్. కొంచెం పెద్దగా అందులో కానీ స్వామి స్టార్ట్ చేస్తాను. ఓం శివాయ నమః, మహేశ్వరాయ నమః, సంభవే నమః, వినాయకనే నమః, సస్యేకరాయ నమః, వామదేవాయ నమః, విరూపాక్షాయ నమః, కవర్దినే నమః, నీలలోహితాయ నమః, శంకరాయ నమః, శూలపాణియే నమః, ఖట్వాంగినే నమః, విష్ణువల్లభాయ నమః, శివవిష్ఠాయ నమః, అంబికానాథాయ నమః, శ్రీకంఠాయ నమః, భక్తవత్సలాయ నమః, భవాయ నమః, సర్వాయ నమః, త్రిలోకేశాయ నమః, శ్రీకంఠాయ నమః, శివప్రియాయ నమః, ఉగ్రాయ నమః, కపాలనే నమః, కామారాయ నమః, అంధకాసురసూదనాయ నమః, గంగాధరాయ నమః, లలాటాక్షాయ నమః, కాలకాలాయ నమః, కృపాణదే నమః, భీమాయ నమః, పరశుహస్తాయ నమః, మృగపాణియే నమః, జటాధరాయ నమః, కైలాసవాసనే నమః, కవచనే నమః, కఠోరాయ నమః, త్రిపురాంతకాయ నమః, వృషాంకాయ నమః, వృషభారుడాయ నమః, భస్మోద్భుళిత విగ్రహాయ నమః, సామప్రియాయ నమః, స్వరమయాయ నమః, త్రయీమూర్తయే నమః, అనీశ్వరాయ నమః, సర్వజ్ఞానాయ నమః, పరమాత్మనే నమః, సోమసూర్యాగ్నిలోచనాయ నమః, హవిషే నమః, యజ్ఞమయాయ నమః, సోమాయ నమః, పంచభక్తాయ నమః, సదాశివాయ నమః, విశ్వేశ్వరాయ నమః, వీరభద్రాయ నమః, గణనాథాయ నమః, ప్రజాపతయే నమః, నిరంజనతసే నమః, దుర్దర్శాయ నమః, గిరీశాయ నమః, గిరీశాయ నమః, అనగాయ నమః, భుజంగభూషణాయ నమః, వర్గాయ నమః, గిరిధన్వినే నమః, గిరిప్రియాయ నమః, ప్రతివాససే నమః, పురారాతే నమః, భగవతే నమః, ప్రమదాధిపాయ నమః, మృత్యుంజయాయ నమః, సూక్ష్మధర్మే నమః, జగద్వ్యాపనే నమః,
जगद्गुरवे नमः व्योमकेशाय नमः महासेनजनकाय नमः चारविक्रमाय नमः रुद्राय नमः भूतपदवे नमः स्थानवे नमः अहितिबुद्ध्याय नमः दिगंबराय नमः अष्टमूर्तये नमः अनेकात्मने नमः सात्विकाय नमः शुद्धविग्रहाय नमः शाश्वताय नमः खंडपरसवे नमः अजाय नमः वासविमोचकाय नमः मृडाय नमः पशुपतये नमः देवाय नमः महादेवाय नमः अव्ययाय नमः हराय नमः कोशदन्तपतये नमः अव्यग्राय नमः दक्षात्परहराय नमः हराय नमः भगनेत्रपतये नमः अव्यक्ताय नमः सहस्राक्षाय नमः सहस्रपतये नमः अपवर्गप्रदाय नमः अनंताय नमः तारकाय नमः परमेश्वराय नमः श्री सांब सदाशिवाय नमः श्री महाकाशी विश्वनाथ स्वामी देवताभ्यो नमः प्रातः काल अष्टोत्तर शतनाम पूजां समर्पयामि उपरें लिंगार्चनम् ओम ऐं ह्रीं श्रीं ओम निद्रपतये नमः ओम निद्रपतान्तिकाय नमः ऊर्ध्वाय नमः ऊर्ध्वलिंगाय नमः हिरण्याय नमः हिरण्यलिंगाय नमः सुवर्णाय नमः सुवर्णलिंगाय नमः दिव्याय नमः दिव्यलिंगाय नमः भवाय नमः भवलिंगाय नमः सर्वाय नमः सर्वलिंगाय नमः शिवाय नमः शिवलिंगाय नमः बलाय नमः बललिंगाय नमः आत्माय नमः आत्मलिंगाय नमः परमाय नमः परमलिंगाय नमः एतत् सोमस्य सूर्यस्य सर्वलिंगाघुस्थापयते पाणिमन्त्रं पवित्रं काशी विश्वनाथ स्वामी देवताभ्यो नमः प्रातः काल अष्टोत्तर शतनाम पूजानन्तरे उत्तरांग पूजार्थे प्रथमे इति धूपम् अगरबत्ती అగరబత్తులు దీపాలు తీసుకోండి కొండ ओम दशांगुलम गंगोपेतं समिरासुतं युक्तं धूपोयं प्रतिपत्तां धूपमाग्रपयामि साक्षात् प्रत्यक्ष धूपं दर्शयामि दीपधूपानन्तरे शुद्धाचमनीयं समर्पयामि
सहना भवतौ सहनौ भुनक्तौ सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शांति शांति शांति। श्रीमान काशी विश्वनाथ स्वामी देवताभ्यो नमः। प्रथमे इति धूपं दर्शयामि। धूपानन्तरे दीपं प्रज्वाल्य दीपार्थे अक्षतपुष्पाणि यं निधायाम् उपरे महानिवेदनार्थे निवेदना निवेदया। దేనికి స్వామి అక్షంతలు ఇస్తా ఉంటది? दक्षिण स्थानेन मंडलं कृत्वा मध्ये ओंकारान् लिखित्वा उपरे स्वर्णबाण्ढं निधाय सच्चद्वा प्रचन्दयामि नैवेद्यं जस्मन् स्वामी सच्चन्द्वा प्रचन्दयामि अमृतमस्तो अमृतो विधानमसि अमृतमस्तो अमृतो विधानमसि ओम प्राणाय स्वाहा समनाय स्वाहा उदानाय स्वाहा अपानाय स्वाहा ब्रह्मणे स्वाहा अमृतमस्तो अमृतो विधानमसि स्वाहा प्रातः काल समये श्रीमान काशी विश्वनाथ स्वामिने नमः नारिकेल नैवेद्यं समर्पयामि कदलीफल नैवेद्यं समर्पयामि द्राक्षाफल निवेदना निवेदयामि विलात फल निवेदना निवेदयामि काश्मीर फल निवेदना निवेदयामि बहुमेज फल निवेदना निवेदयामि धार्मी फल निवेदना निवेदयामि निवेदनानन्तरे शुद्धाचमनीयं समर्पयामि हस्तो प्रक्षालयामि पादौ प्रक्षालयामि मुखे आचमनीयं समर्पयामि मध्ये पानीयं समर्पयामि इति अमृतपानीयं समर्पयामि उपरे श्रीमान काशी विश्वनाथ स्वामिने नमः तांबूलं పెట్టుకోండి नागवल्ली दलायुध सुवर्ण महानिवेदनानन्तरे नागवल्ली दलायुध सुवर्ण पुष्पतांबूलं तांबूलार्थे हर्षदपुष्पाणि यं निधाय लेचा हाथ తీసుకోండి శ్రీమాన్ ఉమా మహేశ్వర స్వామి దేవ